शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चूडामणीकृतभिरुपलयीकृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः पादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलं बुधो विधुमिव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमतं मितेन वत्सा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। इदानीं वाक्ये शक्त्यभावात् तत्र शक्यसम्बन्धरूपलक्षणा अपि न सम्भवति इति पूर्वमेकम् इदम् आगतं खलु। किञ्चिदिव आगत्य आगतम्। इदानीं अत्रैव आगमिष्यति। वाक्ये तु शक्तेरभावात् शक्यसम्बन्धरूपलक्षणापि नास्ति इति मूलम्। ननु शक्यसम्बन्धः न लक्षणा तथा सति वाक्यस्य शक्ति अप्रसिद्ध्या तत्र लक्षणा न स्यात् इति मीमांसक आक्षेपम् इष्टापत्या निराकुरुते वाक्येति। ते किं वदन्ति, यदि शक्यसम्बन्धः एव लक्षणा स्यात् तर्हि वाक्ये शक्त्यभावात् शक्यसम्बन्धरूपलक्षणा सम्भवति इति वाक्ये लक्षणा न स्यात् इति चेत् इष्टापत्ति अस्माकं वाक्ये शक्तिर्नेष्यते। पदस्यैव लक्षणा न तु वाक्यस्य इति निराकरणम्। तर्हि तत्र आशङ्का पुनः ननु गभीरायां नद्यां घोषः इत्यादौ नदीपदस्य नदीतीरे लक्षणा स्वीकारे गभीरपदार्थस्य एकदेशान्वयापत्या पदलक्षणायाः असम्भवेन वाक्यलक्षणा आवश्यकी। तर्हि तेषां मतं किं, वाक्यलक्षणा अपेक्षते। किमर्थमपेक्षते इत्युक्तौ गभीरायां नद्यां घोषः इति प्रयोगः। तत्र गभीरा वस्तुगत्या का भवेत्, तीरं न भवेत्, नदी एव भवेत् गभीरा, गहना इति अभिप्रायः। किन्तु नदीपदस्य नदीतीरे यदि लक्षणा स्वीक्रियते तर्हि गभीरपदार्थस्य कुत्रान्वयः वक्तव्यः, नदीतीरपदार्थैकदेशे नद्यां। किन्तु पदार्थैकदेशे पदार्थान्तरस्य अन्वयः न सम्भवति इति इदं न समीचीनं। पदार्थैकदेशे पदार्थान्तरस्य न अन्वयः, तर्हि एकदेशान्वयः न सम्भवति इत्यतः तत्र तर्हि उपपत्त्यर्थं किं कर्तव्यं, गभीरायां नद्याम् इति अन्तभागस्यैव गभीरनदीतीरे लक्षणा स्वीकार्यम्। अतः वाक्यलक्षणा अपेक्षते इति चेत् उच्यते यत्र तु गभीरायां नद्यां घोषः इत्युक्तं तत्र नदीपदस्य नदीतीरे लक्षणा गभीरपदार्थस्य नद्या सह अभेदान्वयः क्वचिदेकदेशान्वयस्यापि स्वीकृतत्वात्। क्वचित् नाम कुत्र, चैत्रस्य गुरुकुलम् इत्यस्ति। चैत्रस्य गुरुकुलं, गुरुकुलमिति समस्तं पदं, तर्हि गुरुसम्बद्धं कुलम् इति तत्र अस्य अर्थः। तस्य एकदेशे गुरुत्वे एव चैत्रपदार्थस्य अन्वयः। चैत्रस्य इत्यत्र चैत्रनिरूपितत्वं, चैत्रनिरूपितं गुरुत्वं तस्मिन् गुरौ अस्ति। तर्हि एकदेशान्वयः तु तत्र दृष्टः इति कृत्वा क्वचिदेकदेशान्वयः स्वीक्रियते इत्यतः गभीरायां नद्यां घोषः इत्यत्र नदीपदस्य नदीतीरे लक्षणा स्वीकारेऽपि नदीतीरपदार्थैकदेशे नद्यां गभीरपदार्थस्य अभेदेनान्वयः न क्लेशकरः इति उच्यते। पदभेदेन व्युत्पत्तिभेदात् प्रकृते तथा व्युत्पत्तिकल्पनात् इति भावः। एतद्वाक्यस्थ नदीपदस्य एवं रीत्या व्युत्पत्तिकल्पनं स्वीक्रियते व्युत्पत्तिभेदात् आकांक्षाभेदात् अत्र तु स्वीक्रियते तथा, अतः क्लेशः नास्ति। अतः तदर्थं सर्वत्र वाक्ये लक्षणा स्वीकार्या इत्यादिकं तु तत्र नास्ति इति। अनन्तरं नदीपदस्य यदि तत्र एकदेशान्वयो न स्वीक्रियते तदा नदीपदस्य गभीरनदीतीरे लक्षणा गभीरपदं तात्पर्यग्राहकं। तर्हि किमुक्तं, यदि एकदेशान्वयः न स्वीक्रियते, क्वचित् इत्युच्यते खलु, क्वचित् न स्वीक्रियते, तर्हि अत्र न स्वीक्रियते इति यद्युच्यते तर्हि किमुक्तं, नदीपदस्यैव गभीरनदीतीरे तात्पर्यं। तर्हि गभीरपदं निरर्थकं वा चेत् तत् क्षम्यतां तात्पर्यग्राहकं। गभीरनदीतीरे लक्षणा, नदीपदस्यैव गभीरनदीतीरे लक्षणा, अतः क्लेशो नास्ति इति। न च विनिगमनाविरहेण गभीरपदस्य लक्षणा नदीपदं तात्पर्यग्राहकम् इत्यस्यापि वक्तुं शक्यत्वात् कथं नदीपदमात्रे लक्षणा अभिधानमिति वाच्यं। तर्हि कुत्र लक्षणा स्वीकर्तव्या, गभीरायां नद्याम् इत्यत्र नदीपदशब्दस्यैव नदीतीरे लक्षणा, गभीरपदं तात्पर्यग्राहकमिति वा, गभीरपदमेव गभीरनदीतीरे लक्षणा, गभीरपदस्यैव
गभीरनदीतीरे लक्षणा भवतु नदीपदं तात्पर्यग्राहकमिति कुतो नोच्यते इति तथा न प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति नियमः तर्हि नद्याम् इत्यत्र सप्तमी विभक्तिरस्ति तस्य आधेयत्वमर्थः तर्हि प्रत्ययानां नाम प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वं तर्हि तत्र ङि इति प्रत्ययस्य यः अर्थः तस्य प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति नियमः ङि इति सप्तमी विभक्तेः प्रकृतिपदं किं भवति नदी इत्येव भवति गभीरपदं न भवति अतः गभीरपदे यदि लक्षणा स्वीक्रियते तर्हि तस्य वृत्तित्वे कथं वा अन्वयः स्यात् नैव अन्वयः अतः अत्र विनिगमकमस्ति इत्यतः नदीपदस्यैव नदी गभीरनदीतीरे लक्षणा स्वीकार्य गभीरपदं तात्पर्यग्राहकम् इति युज्यते इति तदेव उच्यते न च विनिगमनाविरहेण गभीरपदस्य लक्षणा नदीपदं तात्पर्यग्राहकमित्यस्यापि वक्तुं शक्यत्वात् कथं नदीपदमात्रे लक्षणाभिधानमिति वाच्यं प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वव्युत्पत्तेः उत्तरपदे एव लक्षणायाः उक्तत्वात् उत्तरपदे नाम नदीपदे गभीरायां नद्याम् इत्यत्र नदीपदे एव लक्षणा स्वीकृता अतः विनिगमकमस्ति अतः वाक्यलक्षणा नापेक्षते इदं समाप्तम् इतः प्रभृति स्वतन्त्रः विचारः दिनकर्याम् अत्र मीमांसकमतानुयायिनः वाक्यलक्षणयैवोपपत्तौ गभीरपदस्य तात्पर्यग्राहकत्वकल्पनम् अयुक्तम् वाक्यलक्षणां स्वीकुर्वन्तु तावदेव गभीरायां नद्यां घोषः इत्यत्र सर्वम् उपपद्यते खलु किमर्थं तस्य तात्पर्यग्राहकत्वं गभीरशब्दस्य इति आशंका न च वाक्ये शक्त्यभावात् शक्यसम्बन्धरूपलक्षणापनसम्भवति इति पूर्वमुक्तमेव खलु तदस्त्येव खलु इति चेत् उच्यते तथा न शक्यसम्बन्धः लक्षणः इति किमर्थं स्वबोध्यसम्बन्धः लक्षणः शक्यसम्बन्धः इति न बोध्यसम्बन्धः लक्षणः बोध्यः कः पदार्थः नाम वाक्यार्थोऽपि बोध्यः तर्हि गंगायां घोषः इत्यादौ गंगापदबोध्यस्य प्रवाहस्य सम्बन्धः तीरे इति तत्र लक्षणः बोध्यसम्बन्धः गंगाबोध्यः भवति प्रवाहः तत्सम्बन्धः तीरे अतः बोध्यसम्बन्धः लक्षणः भवतु गभीरायां नद्याम् इति वाक्यस्य बोध्या गभीरा भिन्ना नदी गभीरायां नद्याम् इत्यस्य इति वाक्यस्य बोध्या भवति गभीरा भिन्ना नदी अतः बोध्यः गभीरा भिन्ना नदी तत्सम्बन्धः तीरे अतः गभीरा भिन्न नदी तीरे इति तीरबोधः लक्षणया सम्भवति बोध्यसम्बन्धरूपलक्षणया सम्भवति एवं समासात्मकेऽपि चित्रगुरिति वाक्येऽपि चित्रगुपदस्य अवयवशक्त्या चित्राभिन्नगौः स्वबोध्या स्वजन्यबोधविषयस्यैव स्वबोध्यत्वात् तत्सम्बन्धस्य स्वामिनिसत्वात् इत्याहुः चित्रगुः चित्राः गावः यस्य सः चित्रगुः तर्हि चित्रगो इति वाक्यस्य बोधः चित्राभिन्न बोध्यः भवति चित्राभिन्नगौः बोध्यार्थः चित्राभिन्नगौः तत्सम्बन्धः स्वामिनि अतः स्वजन्यबोधविषयः खलु स्वबोध्या नाम किं स्वजन्यबोधविषयः स्वजन्यबोधविषयः चित्राभिन्नगौः तत्सम्बन्धः स्वामिनि इत्यतः चित्रगुः इति वाक्यस्य चित्राभिन्न गोस्वामी विषयकबोधात् वाक्यात् बोधो जायते इत्यतः क्लेशोऽपि नास्ति तर्हि किं जातं गङ्गायाम् इत्यत्र केवलम् एकस्य पदस्य यत्र लक्षणा तत्रापि सम्भवति यत्र गभीरायां नद्यामिति पदद्वयमस्ति तत्रापि लक्षणा सम्भवति समासस्थलेपि लक्षणा सम्भवति इत्यतः अत्र इदमेव सुलभम् उत्तरपदं पूर्वपदं तात्पर्यग्राहकम् इत्यादिकं वक्तव्यं नास्ति इति कृत्वा वाक्यलक्षणा स्वीकार्या इति ते वदन्ति मीमांसकमतानुयायिनः इत्याहुः इत्येतावत्पर्यन्तं पूर्वपक्षः तन्न स्वबोध्यत्वं हि न स्वजन्यबोधविषयत्वं गंगायां घोषः इत्यादौ गंगायाम् इत्यस्यापि लाक्षणिकत्वापत्तेः स्वबोध्यत्वं यदि स्वजन्यबोधविषयत्वम् इति स्वीकरोति गंगायाम् इत्यत्र गंगायाम् इति भागस्य लाक्षणिकत्वं स्यात् यतो गंगामात्रस्य अतस्तत्त्वेन बोधकत्वं वक्तव्यम् तत्त्वेन बोधकत्वं तदेव उच्यते अधः पश्यतु एकवारं
गंगायां घोषः इत्यत्र गंगापदे एव लक्षणः सर्वानुमता न तु गंगायामिति वाक्ये पदलक्षणायाम् अनुपपत्तेरभावात् गंगायामिति वाक्यजन्यस्यापि गंगातीरवृत्ति वृत्तिरिति शाब्दबोधस्य गंगाविषयकत्वात् तत्सम्बन्धस्य तीरे सत्वात् तादृशवाक्यस्यापि तीरे लाक्षणिकत्वापत्तिरिति भावः। गंगायाम् इति भागस्य बोध्यः कः? गंगातीरवृत्तित्वं। तर्हि स्वबोध्यः सः शाब्दबोधः एव गंगातीरवृत्तित्वान्तः तत्सम्बन्धः तीरे अस्ति। तीरे सत्वात् तीरे लाक्षणिकत्वं गंगायाम् इति वाक्यस्य तीरे लाक्षणिकत्वापत्तिः इति अयमेकम्। अनन्तरं तत्त्वेन बोधकत्वम्। अतः किं वक्तव्यं? तत्त्वेन बोधकत्वं वक्तव्यं। तत्त्वम् अत्र नाम किम् इति चेत् आनुपूर्वी। यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतं तादृश आनुपूर्व्यवच्छिन्न जनकता निरूपित जन्यताशालि बोध विषय संबंधः एव स्वजन्य बोध विषय संबंधो नाम। नाम यादृश आनुपूर्वी विशिष्टस्य लाक्षणिकत्वम् अभिमतं। गंगा इति आनुपूर्वी विशिष्टस्यैव लाक्षणिकत्वम् अभिमतम् इत्यतः तादृश आनुपूर्व्यवच्छिन्न जनकता आनुपूर्वी जनकतावच्छेदकं भवति। अतः आनुपूर्व्यवच्छिन्न जनकता निरूपित जन्यताशाली यः बोधः तादृश बोध विषयः यः तत्सम्बन्धः इति वक्तव्यम्। तत्त्वेन बोध्यत्वं नाम इदं, बोधकत्वं नाम इदं लक्षणावाच्या। तर्हि किं भवति? एवञ्च गंगायामित्यानुपूर्वी न शाब्दबोधजनकतावच्छेदिका इति न वाक्यलक्षणापत्तिः। तर्हि एवं भवति चेदपि अग्रे किं वदन्ति? यदि यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतम् इति यदि उच्यते तर्हि तत्र आनुपूर्वी कस्य धर्मः? पदस्य धर्मः। तर्हि पदमपेक्षते इत्यर्थः। पदज्ञानं नास्ति अत्र, पश्यतु कुत्रापि। यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिप्रेतम् इत्युक्तं। तर्हि तादृश आनुपूर्व्यवच्छिन्न जनकता इत्यत्रापि जनकत्वं पदे एव पर्यवसितं, न तु पदज्ञाने। तर्हि इदानीं तदाश्रित्य प्रकृते प्रश्नः, ननु मौनिश्लोकादौ पदाभावात् ननु मौनिश्लोकादौ पदाभावेऽपि शाब्दबोधोत्पत्त्या मतमिदं न विचारसहम् इति तादृश तर्हि किं वक्तव्यम्? यादृशानुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतं तादृशानुपूर्व्यवच्छिन्न जनकता निरूपित जन्यताशालि बोध विषय संबंधः इति लक्षणाना। परन्तु यादृश आनुपूर्व्यवच्छिन्न ज्ञान जन्य बोध विषय संबंधः नाम यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतं तादृश आनुपूर्व्यवच्छिन्न ज्ञानजन्य बोध विषय संबंधः नाम स्वबोध्य संबंधः नाम स्वनिष्ठ जनकत्वम् इत्यत्र स्वज्ञाननिष्ठ जनकत्वम् इत्यागतम्। स्वज्ञानं नाम किं? पदज्ञानं वा वाक्यज्ञानं वा इत्युक्तौ वाक्यज्ञानमपि सम्भवति। पदज्ञानाद् यथा बोधो जायते वाक्यज्ञानादपि बोधो जायते इति कृत्वा तर्हि कार्यकारणभावः कथं परिवर्तनीयः? इदानीं यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतं तादृश आनुपूर्व्यवच्छिन्न ज्ञान निष्ठ जनकता निरूपित जन्यताश्रय बोध विषय संबंधः लक्षणा इति वक्तव्यम्। इदानीं यादृश आनुपूर्व्यवच्छिन्नस्य लाक्षणिकत्वम् अभिमतं तर्हि वाक्यस्य गभीरायां नद्याम् इति वाक्यस्य तादृश आनुपूर्व्यवच्छिन्न ज्ञान निष्ठ जनकता निरूपित जन्यताश्रय बोध विषय संबंधः इति सम्भवत्येव। इति कृत्वा पुनः वाक्यलक्षणायामेव खलु पर्यवस्यति इति प्रश्ने सति उच्यते न चैतावतापि निर्वहः। अतः इदं न किमर्थम्? अपभ्रंशस्यापि लाक्षणिकत्वापत्तेः। अपभ्रंशशब्दानामपि ज्ञानं सम्भवति। तर्हि तेषामपि ज्ञानात् पुनः वाक्यं बोधो जायते इति कृत्वा अपभ्रंशशब्दानामपि यतः ज्ञानघटितमेव कारणत्वं वक्तव्यं बोधं प्रति ज्ञानघटितमेव वक्तव्यं। ज्ञानघटितं चेत् अपभ्रंशवाक्यज्ञान शब्दज्ञानात् अपभ्रंशश्चेदपि तस्य समीचीनज्ञानं भ्रमात्मकं ज्ञानं सम्भवति खलु। दीना इति अपभ्रंशश्चेदपि नदी इति ज्ञानं सम्भवति। तर्हि दीना इति शब्दादपि शाब्दबोधो जायते वा न वा? तर्हि अपभ्रंशस्यापि लाक्षणिकत्वम् आगतम्। अतः किं वक्तव्यं? तत्त्वावच्छिन्ना या शक्त्यवच्छिन्ना बोधकता सैव निवेश्य नाम आनुपूर्व्यवच्छिन्ना
एवं शक्त्यवच्छिन्ना च या बोधकता जनकता जनकता इत्यर्थः नाम बोधजनकत्वं खलु बोधनिरूपितं जनकत्वं तर्हि अत्र अवच्छेदकत्वेन यथा आनुपूर्वी अस्ति तद्वत् शक्तिरप्यस्ति शक्त्यवच्छिन्ना इति यदा आगतं शक्तिः कुत्र पदे वा वाक्ये वा पदे एव तर्हि त्वयापि स्वबोध्यसम्बन्धः इत्यनेन पुनः आनुपूर्व्यवच्छिन्न शक्त्यवच्छिन्न बोध जनकता निरूपित जन्यताश्रय बोध विषयत्वम् इत्येव वक्तव्यम् एतदपेक्षया शक्यसम्बन्धः इत्येव लघुभूतं खलु अत्रापि शक्तौ एव पर्यवसितं पुनः अतस्तत्त्वावच्छिन्ना या शक्त्यवच्छिन्ना बोधकता सैव निवेश्य तथा च कथं वाक्यस्य लाक्षणिकत्वम् अत्र वस्तुतः मूले इतोपि सम्यक् तत् नैयायिक भूयिष्ठं सर्वं पदं तत्त्वं तादृश आनुपूर्वी तत्त्वावच्छिन्ना इत्यस्ति खलु तत्त्वं तादृश आनुपूर्वी तदवच्छिन्ना नाम आनुपूर्व्यवच्छिन्ना नाम किं तन्निष्ठ अवच्छेदकता निरूपिका निरूपिता तन्निष्ठ अवच्छेदकता निरूपिका या जनकता इति स्वीकरोतु नाम निरूपित अवच्छेद्यता आश्रय जनकता तन्निष्ठ अवच्छेदकता निरूपिका शक्त्यवच्छिन्ना नाम शक्त्यवच्छिन्नत्वं नाम किं शक्तौ विषयत्वं खलु अस्य शक्तौ पदं विषयं भवति खलु तर्हि पदनिष्ठा या पदज्ञाननिष्ठा या जनकता अथवा भवतु पदम् अवच्छेद्यं पदनिष्ठ एकं निमिषम् इदानीं शक्तिज्ञानं खलु प्रकृते स्वीक्रियते जनकत्वेन क्षम्यतां पदज्ञानं खलु स्वीक्रियते पदज्ञानं वा न वा स्वीक्रियते बोधकत्वेन शक्त्यवच्छिन्नत्वं तत्र उक्तं शक्त्यवच्छिन्ना या पदज्ञाननिष्ठा कारणता इत्यागच्छति तर्हि शक्त्यवच्छिन्नत्वं नाम किं शक्तिनिष्ठ अवच्छेदकता निरूपित अवच्छेद्य आश्रयत्वम् अथवा शक्तिनिष्ठ अवच्छेदकता निरूपकत्वम् इयम् अवच्छेदकता केन सम्बन्धेन भवति विषयता सम्बन्धेन भवति यतः शक्तिः इच्छा अतः शक्त्यवच्छिन्ना नाम किं विषयता सम्बन्धावच्छिन्न शक्तिनिष्ठ अवच्छेदकता निरूपिका ज्ञाननिष्ठा या बोधजनकता जनकत्वं खलु अवच्छेद्यम् अतः निरूपिका तर्हि किं जातम् आनुपूर्वी निष्ठा अवच्छेदकता निरूपिका विषयता संबंधावच्छिन्न शक्तिनिष्ठा अवच्छेदकता निरूपिका च या ज्ञाननिष्ठा जनकता तादृश जनकता निरूपित जन्यताश्रय बोध विषय संबंधः इति वक्तव्यम् इदमेव तत्त्वावच्छिन्न शक्त्यवच्छिन्न बोधजनकता स तथा च तादृश आनुपूर्व्यवच्छिन्न शक्तिज्ञानजन्य बोध विषय संबंधः तादृश आनुपूर्व्यवच्छिन्नस्य लक्षणा इति पर्यवसानात् वाक्यस्य शक्त्यभावात् लक्षणकत्वा संभवः इति भावः दिस इज द प्रिसिशन ऑफ एक्सप्रेशन तथा च कथं वाक्यस्य लाक्षणिकत्वं जातम् अतः लाक्षणिकत्वं वाक्यस्य वस्तुतस्तु स्वबोध्यत्वं यदि स्वजन्यशाब्दबोध विषयत्वं तदा गंगायां घोषः इत्यादौ गंगापदे लक्षणा अनुपपत्तिः गंगापदेन तत्र प्रवाह शाब्दबोध अजननेन प्रवाहस्य गंगापद बोध्यत्वा भावात् स्वबोध्य संबंधः इति खलु कुत्र स्वबोध्य संबंधः गंगायां घोषः इत्यत्र स्वबोध्य संबंधः इति वक्तव्यम् वस्तुगत्या गंगायां घोषः इत्यत्र गंगापदात् किं प्रवाहरस्य बोधो भवति वा अतिरिक्तस्थलेषु गंगायां घोषः इति घोषपद असमभिव्याहृतस्थलेषु प्रवाहः बोध्येत किन्तु घोषसमभिव्याहृत गंगापदस्य तु प्रवाहबोध्यत्वं नास्ति प्रवाहः न बोध्यः तर्हि स्वबोध्य सम्बन्धः एव नास्ति खलु
अतः गङ्गाशब्दस्य लाक्षणिकत्वमेव न स्यात्। त्वया पूर्वं किमुपपादितं स्वबोध्यः प्रवाहः तत्सम्बन्धः तीरे इत्युक्तम्। इदानीं स्वबोध्यः एव न भवति। कुत्र स्वबोध्यत्वं वक्तव्यं? विशिष्य तत्तत् स्थलेषु खलु लाक्षणिकत्वं शक्तिकत्वं शक्तत्वं च वक्तव्यं। तर्हि गङ्गायां घोषः इति घोषसमभिव्याहृत गङ्गाशब्दः यत्र अस्ति तत्र तु तस्य प्रवाहः न बोध्यः। तर्हि बोध्यः प्रवाहः न भवति चेत् तत्सम्बन्धरूपलक्षणः इति न सम्भवति इति कृत्वा गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य लाक्षणिकत्वमेव न स्यात्। नाम तु इदं सर्वं पुनः तस्य खण्डनार्थम् इदं पुनः उत्थाप्य पुनः खण्डिते। वस्तुतस्तु स्वबोध्यत्वं यदि स्वजन्यबोधविषयत्वं स्वजन्यशाब्दबोधविषयत्वम् इति यद्युच्यते तदा गङ्गायां घोषः इत्यादौ गङ्गापदेन लक्षण अनुपपत्तिः गङ्गापदेन तत्र प्रवाहशाब्दबोध अजननेन प्रवाहस्य गङ्गापदबोध्यत्वाभावात्। किन्तु किं वक्तव्यं? शक्त्या स्वजन्यबोधविषयत्वं वक्तव्यं। नाम आदौ किं स्वबोध्यत्वं नाम स्वजन्यशाब्दबोधविषयत्वं चेत् शाब्दबोधस्तु तीरस्यैव भवति न तु प्रवाहस्य इति कृत्वा लाक्षणिकत्वमेव न स्यात्। तद्वारणार्थं किं वक्तव्यं? शक्त्या स्वजन्यबोधविषयत्वं नाम शक्त्या यः स्वजन्यबोधः नाम शक्तिज्ञानसहकृत पदज्ञानेन यः जायमानः शक्तिज्ञानसहकारेण जायमानः यः बोधः तादृशबोधविषयसम्बन्धः इति वक्तव्यम्। तर्हि शक्तिज्ञानमित्याख्यतं चेत् तत् कस्य सम्भवति? वाक्यस्य वा पदस्य वा इति। अतः किन्तु शक्त्या स्वजन्यज्ञानविषयत्वं तद्वाच्यं न च शक्त्येत्यधिकं। किमर्थं शक्त्या इति वक्तव्यं? शक्त्या इति मास्तु इति चेत् नाम इदानीं कः सः शाब्दबोधः इति मास्तु बोधः इति भवति इति चेत् सोऽपि शक्त्या इत्येव वक्तव्यं। नास्ति शक्त्या इति न वदामि चेत् समवायेन आकाशस्य बोधः स्यात्। सः क्लेशस्तु अस्ति एव। समवायेन घटपद स्मारित आकाशस्यापि स्वबोध्यत्वापत्या तत्सम्बन्धज्ञानात् घटपदेन पटादेश शाब्दबोध प्रसंगात्। अतः शक्त्या स्वबोध्यसम्बन्धः इत्येव वक्तव्यं। किञ्च इतोपि नाम किञ्च नाम अयमेकः क्लेशः जातः। स्वबोध्यत्वं तत्र वक्तुं सुलभं नास्ति। शक्त्या इत्येव वक्तव्यं। शक्त्या चेत् पुनः लक्षणः वाक्यस्य न सम्भवति। किञ्च एवमेव न गभीरायां नद्याम् इति सप्तम्यन्तस्य गभीर नदीतीर लक्षकत्वे घोषे तादृश आधेयताबोध अनुपपत्तिः आधेयता बोधक पदाभावात्। तादृश तीर आधेयता बोध अनुपपत्तिः। इदानीं किं भवति? गभीरायां नद्याम् इत्यत्र सप्तम्यन्तस्य लाक्षणिकत्वम् उच्यते वा? कस्य उच्यते? यदि सप्तम्यन्तस्य लाक्षणिकत्वम् उच्यते तर्हि सप्तम्यन्तस्य कुत्र लक्षणा? गभीराभिन्न नदी नद्यां लक्षणा। बोधस्तु कथम् इष्यते? गभीराभिन्न नदी तीरवृत्तिर्घोषः इति खलु बोधः इष्यते। वृत्तित्वं कुतो लभ्यते? वृत्तित्ववाचकं शब्दमेव नास्ति, तद् पदमेव नास्ति तत्र। अतः वृत्तित्वविषयकशाब्दबोधः तत्र न सम्भवति। तदेव उक्तं। किञ्च गभीरायां नद्यामिति सप्तम्यन्तस्य गभीर नदी तीर लक्षकत्वे घोषे तादृश तीर आधेयत्वा बोध अनुपपत्तिः। किमर्थम्? आधेयता बोधक पदाभावात्। किमर्थं? सप्तम्यन्तस्य वस्तुगत्या यत् आधेयता बोधकं सप्तमी विभक्तिः बोधिका तदन्तस्यैव खलु पुनः लक्षणा स्वीकृता। अतः आधेयता बोधक पदाभावात् न सम्भवति। मास्तु तथा मास्तु। आधेयता सम्बन्धेन अन्वयः। नाम इदानीं कथं भवति? गभीरायां नद्यामिति सप्तम्यन्तस्य गभीराभिन्न नदीतीरे लक्षणा गभीराभिन्न नदीतीरम् इति बोधः। तस्य आधेयता सम्बन्धेन घोषे अन्वयः। अतः क्लेशः नास्ति। आधेयतायाः प्रकारतया अन्वयः बहुत्र उच्यते खलु। आधेयता सम्बन्धेन अन्वयः भवतु इति चेत् नामार्थयोः साक्षात् भेदसम्बन्धेन अन्वयस्य अव्युत्पन्नत्वात् इति कश्चन नियमः। इदानीं किं जातं? गभीराभिन्न नदीतीरमिति सप्तम्यन्तभागस्य खलु तत्र विभक्त्यर्थः नास्ति। विभक्त्यर्थः इति किमपि नास्ति। तर्हि विभक्त्यर्थम् अद्वारीकृत्य द्वयोः नामार्थयोः मध्ये भेदसम्बन्धेन अन्वयः व्युत्पन्नः। नाम केवलम् अभेदसम्बन्धेनैव अन्वयः सम्भवति नीलोघटः इत्यादि स्थलेषु। भेदसम्बन्धेन नाम अभेदातिरिक्तसम्बन्धेन अधेयतासम्बन्धेन नामार्थयोः मध्ये अन्वयः न सम्भवति। तदेव उच्यते। नामार्थयोः
भेदसम्बन्धेन अन्वयस्य अव्युत्पन्नतया आधेयता सम्बन्धेनापि तीरस्य घोषादौ अन्वय असम्भवात् जातं वा अग्रे गभीरायां नदी इति सप्तमी शून्यभागस्य तीरे लक्षणा तर्हि कः क्लेशः तव आधेयताबोधकं पदं नास्ति खलु आधेयताबोधकं किं सप्तमी तर्हि तद् तथैव भवतु गभीराभिन्ननदीतीर इति प्रकृत्यन्तभागस्य गभीराभिन्ननदीतीरे लक्षणा आधेयतावाचकः अस्ति अतः तस्य आधेयतायाम् अन्वयः आधेयत्वस्य च घोषे अन्वयः इति दृष्ट्वा आधेयताविषयकशाब्दबोधोऽप्युपपद्यते कः क्लेशः कोऽपि नास्ति तर्हि अन्यः नियमः अस्ति किमस्ति प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् तर्हि पुनः पूर्वमपि आगतं प्रत्ययानाम् इदानीं सप्तमी इति प्रत्ययः सप्तमी विभक्तिः प्रत्ययः तदर्थस्य प्रकृत्यर्थान्वितत्वं वक्तव्यम् सप्तम्याः प्रकृतिः का नदी इति मात्रमेव गभीरायां नदी इति न किन्तु इदानीं तु पूर्वं किमुक्तं गभीराभिन्न नदी इति भागस्य खलु गभीराभिन्न नदी तीरे लक्षणा उक्ता तर्हि किं जातम् इदानीं प्रकृत्यर्थः नास्ति तस्य प्रकृत्यर्थः सः न अतः तदन्वितस्वार्थबोधकत्वं न सम्भवति अतः गभीराभिन्न नदी इति भागस्य गभीराभिन्न नदी तीरे लक्षणा तस्य आधेयतायाम् अन्वयः इत्यपि वक्तुं न शक्यते प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थ पूर्वं किमागतं नामार्थयोः भेदसम्बन्धेन अन्वयस्य अव्युत्पन्नत्वात् अत्र प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वा व्युत्पत्तेः गभीरायां नदीति भागस्य सप्तमी प्रकृतित्वाभावात् जातम् इदानीं पुनः न च गभीरायां नद्यामिति सप्तम्यन्तस्य गभीराभिन्न नदीतीरवृत्तित्वे लक्षणास्तु तर्हि किमागतं पूर्वं वृत्तित्वं खलु शाब्दबोधेन विषयः तर्हि वृत्तित्वान्तं भवतु गभीराभिन्न नदीतीरे किमर्थं गभीराभिन्न नदीतीरवृत्तित्वे इति सप्तम्यन्तभागस्य गभीरायां नद्यामित्यस्यैव लक्षणा भवतु तर्हि तस्य अन्वयः सम्भवति खलु इति चेत् लक्षणास्तु इति न शङ्क्यं तादृशतीरवृत्तित्वस्य घोषादौ अन्वयानुपपत्तेः किमर्थं नामार्थयोः भेदसम्बन्धेन अन्वयस्य अव्युत्पन्नत्वात् इदानीं तीरवृत्तित्वम् इति उच्यते तीरवृत्तित्वस्य केन सम्बन्धेन घोषे अन्वयः वक्तव्यः स्यात् केन सम्बन्धेन गभीराभिन्न नदी तीरवृत्तित्वं घोषे केन सम्बन्धेन अन्वयति आश्रयता सम्बन्धेन आश्रयता संबंध आश्रयता इति किं भेद संबंधो वा भेद संबंधो वा भेद संबंधः भेद संबंधे पुनः पूर्वम् उक्तं खलु नामार्थयोः भेद संबंधेन साक्षात् भेद संबंधेन अन्वयः व्युत्पन्नः तर्हि तदागतः अतः गभीराभिन्ननदीतीरवृत्तित्वं सप्तम्यन्तभागस्याप्यर्थः इत्यपि न सम्भवति तादृशतीरवृत्तित्वस्य घोषादौ अन्वयानुपत्तेः नामार्थयोः भेदसम्बन्धेन अन्वयस्य अव्युत्पन्नत्वात् सप्तम्यन्तभागस्य तादृशनदीतीरवृत्तौ लक्षणामुप्यगम्य तस्याभेदेन घोषादौ अन्वयः तर्हि भवतु तर्हि कः क्लेशः भेदसम्बन्धेन अन्वयः न सम्भवति खलु तर्हि अभेदसम्बन्धेन अन्वयः यथा स्यात् तथा क्रियते तर्हि किं क्रियते गभीरायां नद्यामिति सप्तम्यन्तभागस्य गभीराभिन्ननदीतीरवृत्तित्वविशिष्टे लक्षणा नदीतीरवृत्तित्व विशिष्टे नदीतीरवृत्तिः यथा इदानीं नीलो घटः इति वत् जातम् अभेदसम्बन्धेन अन्वयस्तु सम्भवति खलु तर्हि गभीराभिन्ननदीतीरवृत्तिः तस्य वृत्तेः केन सम्बन्धेन अभेदसम्बन्धेन घोषे अन्वयः अतः न कोऽपि क्लेशः इदानीं नामार्थयोः भेदसम्बन्धेन अन्वयः व्युत्पन्नः इति नियमस्यापि अत्र प्रसारः नास्ति प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति नियमस्य भङ्गोऽपि अत्र किमपि नास्ति अतः सर्वं सुस्थम् अतः वाक्यलक्षणा भवतु इत्यपि न किमर्थम् अभेदेन अन्वयबोधे किमस्ति किं स्वसमान विभक्तिकेन पूर्ववृत्ति किमपि उच्यते व्युत्पत्तिवादे प्रथमं वाक्यम् आगच्छति कुत्र अभेदसम्बन्धेन अभेदः सम्बन्धः भवति इत्युक्तौ समानविभक्तिकस्थले एव नीलो घटः घटपदार्थ नीलपदार्थयोः अभेदेन कथं सम्बन्धः भवति इत्युक्तौ समानविभक्तिकत्वात् अभेदश्च स्वसमानविभक्तिकेन
स्वाभ्यहितपूर्ववर्तिना च बोध्यम् इति भवति। तर्हि अभेदः तत्रैव भवति यत्र उभयोः पदार्थयोः ययोः पदार्थयोर्मध्ये अभेदसम्बन्धः तयोः तद्वाचकपदयोः समानविभक्तिकत्वम् इति तत्र तन्त्रम्। प्रकृते तु गभीरायां नद्याम् इति सप्तम्यन्तं घोषः इति प्रथमान्तम्, अतः तस्य घोषपदार्थे अभेदसम्बन्धेन वृत्तिपदार्थस्य अन्वयस्य तादृशवृत्तेः अन्वयः न सम्भवति। अभेदान्वयबोधे समानविभक्तिकत्वस्य तन्त्रत्वादित्यास्तां विस्तरः। अतः कथञ्चिद्वा भवतु वाक्ये लक्षणा न सम्भवति पदे वाक्ये शक्त्यभावात्, अतः स्वबोध्यसम्बन्धः अपि लक्षणा इति वक्तुं न शक्यते।